येनाक्षरसमाम्नाय मधिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। अथ पाणिनीयसूत्रपाठे प्रथमाध्याये प्रथमः पादः। वृद्धिरादैश् अदेङ्गुणः को गुणवृद्धि न धातुलोप आर्धधातुके किंते च दीधिवेवीटां हलोऽनन्तरः संयोगः मुखनासिका वचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाझलौ ईदुते द्विवचनं प्रक्रियम् अदसोमात् से निपात एका जनांग ओत संबुद्धौ साकल्यस्य तावनार्से उयः ईदुतौ च सप्तम्यर्थे दाधागुधा आद्यन्तपदेकस्मिन् तरप्तमपौघः बहुगणवतुडति संख्या श्रान्ता षट् डति च तक्तवतु निष्ठा सर्वादीनि सर्वनामानि विभाषादिक समासे बहुव्रीहौ न बहुव्रीहौ तृतीया समासे द्वन्द्वे च विभाषाजसि प्रथमचरमतयाल्पार्धकतिपयनियमास पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायां समज्ञातिधनाख्यायाम् अन्तरं बहिर्योगोपसंज्ञानयोः स्वरादिनिपातमव्ययम् तद्धितस्सा सर्वविभक्तिः कृन्मेजन्तः क्त्वातोऽशुनकशुनः अव्ययीभावस्य श्रीसर्वनामस्थानं सुडनपुंसकस्य न वेति विभाषा यज्ञणः सम्प्रसारणम् आद्यन्तौ टकितौ मिदचुन्त्यात् परः ये च इक्ह्रस्वादेशे षष्ठीस्थाने योगा स्थानेन्तरतमः उरण्रपरः अलुन्त्यस्य ङिच्च आदेः परस्य अनेकाल्सित्सर्पस्य स्थानिवदादेशो नल्विधौ अचः परस्मिन् पूर्वविधौ न पदान्त द्विर्वचन वरे यलोप स्वर सवर्णानुस्वार दीर्घ जश्चर्विदिषु द्विर्वचनेचि अदर्शनं लोपः प्रत्ययस्य लुक्स्लोलुपः प्रत्ययलोपे प्रत्ययलक्षणं न लुमताङ्गस्य अचोन्त्यादिति अलोन्त्यात् पूर्वोपधा तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य संरूपं शब्दस्य शब्दसंज्ञा अणुदित्सवर्णस्य च प्रत्ययः तपरस्तत्कालस्य आदिरन्तेन सहिता येन विधिस्तदन्तस्य वृद्धिर्यस्याचामादिस्तद्वृद्धं वा नामधेयस्य वृद्धसंज्ञा वक्तव्या त्यदादीनि च इङ् प्राचां देशे शैशिकेष्विति वक्तव्यम्। येनाक्षरसमाम्नाय मधिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरा पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं ध्वस्तं तस्मै पाणिनये नमः।